नमस्काराः सुहृदः सर्वेषां भवतां स्वागतम् अस्ति। सिद्धांत कौमुद्याः द्वादि प्रकरण पाठे अद्य चतुस्त्रिंशदधिकशततमः पाठो वर्तते। तथैव अस्ति नु चतुस्त्रिंशदधिक चतुश्चत्वारिंशदधिक चतुश्चत्वारिंशदधिकशततमः पाठः प्रवर्तते। तत्र ये सन्ति भवन्तः उपस्थिताः तेषां सर्वेषां स्वागतम् अस्ति। विगते पाठे भ्रंसु अवस्रंसने इति पर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य स्रम्भु विश्वासे इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। विश्वासे अर्थे उदित स्रम्भ धातुः वर्तते। उपदेशे नकारः वर्तते, नकारस्य अनुस्वारे परसवर्णे मकारो भवति। स्रम्भ इति रूपम् अस्ति। तस्य लटि स्रम्भते, लिटि सस्रम्भे, लुटि स्रम्भिता, लृटि स्रम्भिष्यते, लोटि स्रम्भताम्, लङि अस्रम्भत, विधिलिङि स्रम्भेत, आशीर्लिङि स्रम्भिशिष्ट, लुङि परस्मैपदे चले स्थाने अंगादेशे अंगहंगित्वात् उपधायाः नकारस्य लोपे रूपं भवति अस्रभत्। अस्रभत्, अस्रभताम्, अस्रभन्, अस्रभः, अस्रभतम्, अस्रभत, अस्रभम्, अस्रभाव, अस्रभाम। आत्मनेपदे चलिए सिजादेशे सिचः इडागमे अस्रम्भिष्ट, अस्रम्भिषाताम्, अस्रम्भिषत, अस्रम्भिष्ठाः, अस्रम्भिषाताम्, अस्रम्भिध्वम्, अस्रम्भिषि, अस्रम्भिष्वहि, अस्रम्भिष्महि, लृङि अस्रम्भिष्यत। दन्त्यादिरयम् अस्य धातोः आदिः वर्णः दन्त्यः सकारो वर्तते। स्रम्भ धातुः अस्ति। तालव्यादिस्तु प्रमादे गतः। प्रमादे अर्थे तालव्य शकारादिः श्रम्भु धातुः अस्मिन्नेव द्वादि प्रकरणे पूर्वं गतः अस्ति। सोऽपि आत्मनेपदी अस्ति। श्रम्भते अर्थात विश्वसिति, विश्वसिति। श्रम्भते अर्थात विश्वसिति। यदि तालव्य शकारवान श्रम्भते तर्हि प्रमाद्यति, प्रमाद्यति इत्यर्थो भवति। यद्यपि तत्रापि श्रम्भु विश्वास श्रम्भु प्रमादे इति पठित्वा अयं दन्त्यादिरपि अस्ति इति उक्तं ग्रन्थकारेण। तालव्यादिः अपि अस्ति, प्रमादे अर्थे दन्त्यादिरपि अस्ति, परन्तु अत्र दन्त्यादिरेव वर्तते। अग्रे अति प्रसिद्धो धातुः वर्तते वृतु वर्तने। वर्तने अर्थे उदित वृत धातुः अस्ति। वर्तन शब्देन व्यवहारः अपि गृह्यते, सत्तापि गृह्यते। अस्य धातोः सत्तार्थस्तु प्रसिद्ध एव। अस्ति इत्यर्थे, भवति इत्यर्थे, वर्तते इत्यस्य प्रयोगो भवति। अद्य किं वर्तते, किं भवति इत्यर्थे किं वर्तते प्रयोगः क्रियते। अयं कः वर्तते, अयं कः अस्ति अथवा अयं कः वर्तते, एतादृशः प्रयोगास्तु
सुतरां प्रसिद्धाः सन्त्येव वर्तनं व्यवहारः अपि भवति। यस्मिन् यथा वर्तते यो मनुष्यस्तस्मिंस्तथा वर्तितव्यं स धर्मः। प्रसिद्धम् अस्ति महाभारतीयम्। यः पुरुषः येन सह यथा व्यवहरति तेनापि तेन सह तथैव व्यवहर्तव्यम्। सद्व्यवहारं करोति सद्व्यवहारः कर्तव्यः, असद्व्यवहारं करोति चेत् असद्व्यवहारोऽपि कर्तव्य एव। षठे शाठ्यं समाचरेत्। षठं प्रति साधुता नेष्टा इति शास्त्रकाराः वदन्ति। भवतु। वृत्त धातोः लटि लकारे रूपाणि प्रसिद्धत्वात् सर्वाणि उच्यन्ते। वर्तते, वर्तेते, वर्तन्ते, वर्तसे, वर्तेथे, वर्तद्वे, वर्ते, वर्तावहे, वर्तामहे। लिटि प्रथम पुरुषे वचने लिटः स्थाने तादेशे तस्य एषादेशे अनुबंध लोपे वृत्त ए इत्यत्र धातोर द्वित्वे पूर्वे पूर्वस्य अभ्यास संज्ञायाम अभ्यासे उरत इति ऋकारस्य अत्वे रपरत्वे ततः हलादि शेषे वृत्त ए प्रत्ययस्य कित्वात् गुणाभावे उपधाया ऋकारस्य गुणो न भवति किंति च इति निषेधात् रूपाणि भवन्ति ववृते ववृताते ववृतिरे ववृतिषे ववृताते ववृतिद्वे ववृते ववृतिवहे ववृतिमहे। लुटि तासः इडाग में उपधाया ऋकारस्य गुणे रपरत्वे वर्तिता वर्तितारौ वर्तितारः वर्तितासे वर्तितासाथे वर्तिताद्वे वर्तिताहे वर्तितास्महे वर्तितास्महे। इदानीं दृष्टो लकारस्य रूपाणि वक्तव्यानि। तत्र विशेषः अस्ति। को विशेषः अस्ति? तत्र विकल्पेन परस्मैपदं विधीयते। तदर्थं सूत्रमस्ति। किं? वृद्भ्यः स्यसनोः। वृद्भ्यः इति पंचमी बहुवचनान्तं, स्यसनोः इति सप्तमी द्विवचनान्तं, स्यश्च संश्च इति स्यसनौ तयोः स्यसनोः। अत्र शेषात् कर्तरि परस्मैपदम् इति सूत्रात् परस्मैपदम् इति पदम् अनुवर्तते। वा स्यात् वा इत्यपि पदम् अनुवर्तते। यथा द्युद्भ्यो लुङि इत्यत्र तथैव अत्रापि द्युद्भ्यो लुङि इति सूत्रादनन्तरम् एव इदं सूत्रं वर्तते। एकनवतितमं वर्तते प्रथमाध्यायस्य तृतीय पादे द्युद्भ्यो लुङि। द्विनवतितमं वर्तते इदं सूत्रम्। तर्हि सूत्रस्य अर्थो भवति वृतादिभ्यः। यथा द्युद्भ्यो लुङि इत्यत्र उक्तं बहुवचन निर्देशेन आदिग्रहणं क्रियते द्युद्भ्यः अर्थात् द्युतादिभ्यः। तथैव अत्रापि वृद्भ्यः इति बहुवचन निर्देशात् वृतादेः ग्रहणं क्रियते। वृद्भ्यः अर्थात् वृतादिभ्यः। विहितस्य लस्य स्थाने परस्मैपदं वा स्यात्। विकल्पेन परस्मैपद संज्ञकाः आदेशाः भवन्ति इति वादयः। कदा? तस्ये सनि च स्यसनुः। स्यो विषये शन विषये च। शन विषये इत्यस्य अर्थः सन्नन्तात्।
स्यो विषये इत्यस्य अर्थः स्ये भाविनी, यत्र स्यः भावी वर्तते प्रत्ययः तत्र कुत्र भावी भवति स्यः लृटि लृङि च तेन अयम अर्थः फलति। लृटि लकारे लृङि लकारे च वृतादिभ्यः धातुभ्यः लस्य स्थाने परस्मैपदं विकल्पेन भवति एवं सन्नन्तादपि विकल्पेन परस्मैपदं भवति। तो वृतु धातो हो लृटि लकारे लृटः स्थाने परस्मै लृटः स्थाने आत्मने पदे प्रथम पुरुषैक वचने तादेशे नित्यं प्राप्ते तम बाधित्वा स्य प्रत्ययस्य भावित्वात् स्य विषयत्वात् अत्र वृद्भ्यः स्यासनोः इति सूत्रेण विकल्पेन परस्मै पदं भवति। अतः परस्मै पदे प्रथम पुरुषैक वचने दृढः स्थाने तिवादेशो भवति, तदनन्तरं स्य प्रत्ययः भवति, तस्य च इडागमः प्राप्तो भवति। बलाद्यार्धातुकत्वात् स्यस्य इडागमः नित्यं प्राप्तः आर्धातुकस्य बलादे इति सूत्रेण। तन्निषेधार्थम अपि सूत्रम उपन्यस्यते न वृद्भ्यश्चतुर्भ्यः। अत्रापि सूत्रे वृद्भ्यः इति बहुवचन निर्देशेन वृतादिभ्यः इत्यर्थो गृह्यते। वृतादिभ्यः चतुर्भ्यः धातुभ्यः चत्वारः धातवः सन्ति वृतु वर्तने, तदनन्तरं वृधु वृद्धौ श्रीधु शब्दकुत्सायां स्यन्दु प्रश्रवणे एते चत्वारः धातवः सन्ति। एभ्यः चतुर्भ्यः धातुभ्यः विहितस्य सकारादेः आर्धधातुकस्य इण न स्यात् तङानयोरभावे। तङानयोरभावे अयम अर्थः कथं जातः? गमेरिट् परस्मैपदेषु इति सूत्रमस्ति। तत्र परस्मैपदेषु इत्यस्य पदस्य व्याख्याकृद्भिः आचार्यैः अर्थः कृतः। परस्मैपदम् अर्थात् आत्मनेपदाभावः। आत्मनेपदं भवति तङानौ, तङानावात्मनेपदम् इति सूत्रेण तङानयोः आत्मनेपद संज्ञा विहिता। अतः परस्मैपदम् इत्यस्य अत्र अर्थः अस्ति तङानयोः अभावे। तेन यस्य परस्मैपद संज्ञापि नास्ति आत्मनेपद संज्ञापि नास्ति तादृशः अपि प्रत्ययः ग्राह्यो भवति। यथा त्रिच् प्रत्ययः तस्य नास्ति आत्मनेपद संज्ञा न वा परस्मैपद संज्ञा। तद विषयेपि इदं सूत्रं प्रवर्तते गमेरिट् परस्मैपदेषु। संजिगमिषिता त्रिजन्तम् इदं रूपं तत्र त्रिच् प्रत्यय विषयेपि इडागमो भवति गमेरिट् परस्मैपदेषु इति सूत्रेण। यथा गमिष्यति इत्यत्र भवति। गम धातुः अनिट् वर्तते, अनिट् कारिकासु गमः पाठः अस्ति। अनिट्त्वेपि गमिष्यति इत्यत्र इडागमो भवति। केन भवति? गमेरिट् परस्मैपदेषु इति सूत्रेण। तत्र गमिष्यति इति तिप् परस्मैपदम् अस्ति। अतः तद् विषये स्य प्रत्ययस्य इडागमः भवति नित्यं, तेन नित्यं विधीयते इडागमः। ततः एव परस्मैपदेषु इति पदस्य अत्रापि अनुवृत्तिरस्ति। तत् सूत्रम् इड् विधायकम्, इदं सूत्रम् इण निषेधकम्।
तो परस्मै पदेषु इति पदस्य तत्र यः अर्थः स एव अर्थः अत्रापि गृह्यते। कः अर्थः? तङानयोः अभावे, तङः अविषये आनस्य च अविषये। यत्र परस्मैपद विषयः अस्ति तत्रापि अयत्र परस्मैपद भिन्न आत्मनेपद भिन्न प्रत्ययस्य विषयः अस्ति तत्रापि इदं सूत्रं प्रवर्तते, तङानयोः अभावे प्रवर्तते। किं भवति? एभ्यः वृतादिभ्यः चतुर्भ्यः धातुभ्यः परस्य सकारादेः आर्धधातुकस्य, आर्धधातुकस्य इति पदस्य तु अनुवृत्तिरस्ति आर्धधातुकस्य बलादेः इति सूत्रात्। इट् इत्यस्य अनुवृत्तिरस्ति गमेरिट् परस्मैपदेषु इति सूत्रात्। न इति पदम् अत्रैव वर्तते। सकारादेः इति अर्थः कथं जातः? तत्र वक्तव्यं से शिचि कृत चृत छ्रिद त्रिद नृतः इति सूत्रात् से इति सप्तम्यन्तं पदम् अनुवर्तनीयम्। तद विशेषणं भवति आर्धातुक पदस्य। अतः से इत्यस्य तदादि विधिना अर्थो भवति सकारादेः आर्धधातुकस्य। सकारादि यत् आर्धधातुकं तस्य इडागमो न भवति, इण निषेधो भवति। अनेन सूत्रेण किं क्रियते? वृतादिभ्यः चतुर्भ्यः धातुभ्यः परस्य सकारादेः आर्धधातुकस्य प्राप्तस्य इडागमस्य निषेधो विधीयते। कदा? तङानयोः अभावे। अर्थात परस्मैपद विषयेपि परस्मैपद भिन्न आत्मनेपद भिन्न विषयेपि। लृटि लकारे सकारादि अर्धधातुकः प्रत्ययः वर्तते स्यः, तस्य स्य प्रत्ययस्य यः इडागमः प्राप्तः अर्धधातुकस्य बलादेः इत्यनेन तस्य इडागमस्य अनेन सूत्रेण निषेधः क्रियते। अतः परस्मैपदे इडागमो न भवति। तर्हि धातोः उपधायाः गुणे कृते तप्रत्वे च किं रूपं जायते? वर्त्स्यति। दृष्टि लकारे परस्मैपदे रूपं जातं वर्त्स्यति। एवमेव अन्यानि रूपाणि वर्त्स्यति, वर्त्स्यतः, वर्त्स्यन्ति, वर्त्स्यसि, वर्त्स्यथः, वर्त्स्यथ, वर्त्स्यामि, वर्त्स्यावः, वर्त्स्यामः। एतानि परस्मैपदे रूपाणि जातानि। परस्मैपदं विकल्पेन भवति। पक्षे आत्मनेपदी धातुरस्ति, आत्मनेपदे रूपाणि जायन्ते। आत्मनेपदे तु इण निषेधो न भवति, तङानयोः अभावे भवति इण निषेधः। तन्तु आत्मने पदम् अस्ति, अतः तत्र नित्यम् इडागमो भवति। स्य प्रत्ययस्य इडागमे धातोः उपधायाः गुणेरपरत्वे स्य प्रत्ययावयवस्य सकारस्य आदेश प्रत्यययोः इति इणः इकारात् परस्य मूर्धन्यादेशे रूपाणि भवन्ति। वर्तिष्यते, वर्तिष्येते, वर्तिष्यन्ते, वर्तिष्यसे, वर्तिष्येते, वर्तिष्यद्वे, वर्तिष्ये, वर्तिष्यावहे, वर्तिष्यामहे। एवं च लृटि द्विविधानि रूपाणि जातानि, तथैव लृङि अपि द्विविधानि रूपाणि भवन्ति। अग्रे लोटि लकारे वर्ततां, वर्तेतां, वर्तन्तां, वर्तस्व, वर्तेतां, वर्तध्वं, वर्तै, वर्तावहै, वर्तामहै। लङि अवर्तत, अवर्तेतां, अवर्तन्त, अवर्तथा, अवर्तेथां, अवर्तध्वं, अवर्ते, अवर्तावहि, अवर्तामहि। विधिलिङि वर्तेत, वर्तेयातां, वर्तेरन्,
वर्तेथाः वर्तेयाथां वर्तेत्वं वर्तेय वर्तेवहि वर्तेमहि। आशीर्लिंगी वर्तिशिष्ट वर्तिशीयास्तां वर्तिशीरन् वर्तिशिष्ठाः वर्तिशीयास्तां वर्तिशीध्वं वर्तिशीय वर्तिशीवहि वर्तिशीमहि। अत्र यद्यपि सकारादिः प्रत्ययः अस्ति आर्धातुक संज्ञकः, तथापि इण निषेधो अत्र न भवति, यतोहि अत्र परस्मैपदं नास्ति, आत्मनेपदम् अस्ति। इण निषेधस्तु तङानयोः अभावे भवति, अत्र तङ अस्ति। अग्रे लुङि लकारे किं भवति? द्योदिभ्यो लुङि इति सूत्रेण विकल्पेन परस्मैपदं विधीयते। परस्मैपदे चलेः स्थाने अङ्गादेशो भवति। पुषादि द्युताद्य लृदितः परस्मैपदेषु द्युतादिगणः प्रचलति। द्युतादित्वात् चलेः अङि अङ्गित्वात् गुणाभावे रूपं भवति। अवृतात् अवृतताम् अवृतन् अवृतः अवृततम् अवृतत अवृतम अवृताव अवृताम। आत्मनेपदे चलेः सिचि सिचः इडागमे अवर्तिष्ठ अवर्तिषाताम् अवर्तिषत अवर्तिष्ठाः अवर्तिषाथाम् अवर्तिध्वम् अवर्तिषि अवर्तिष्महि अवर्तिष्महि। एवं द्विविधानि रूपाणि जातानि। तथैव लृङि लकारे अपि विकल्पेन परस्मैपदं भवति। वृद्भ्यः शसनोः इति सूत्रेण परस्मैपदे न वृद्भ्यश्चतुर्भ्यः इति सूत्रेण इण निषेधो भवति। यथा लृटि तथैव लृङि अपि परस्मैपदे अवर्त्स्यत् अवर्त्स्यताम् अवर्त्स्यन् अवर्त्स्यः अवर्त्स्यतम् अवर्त्स्यत अवर्त्स्यम् अवर्त्स्याव अवर्त्स्याम। आत्मनेपदे इडागमो भवति। अवर्तिष्यत अवर्तिष्येताम् अवर्तिष्यन्त अवर्तिष्यथा अवर्तिष्येताम् अवर्तिष्यध्वम् अवर्तिष्ये अवर्तिष्यावहि अवर्तिष्यामहि। एवं प्रकारेण सर्वेषु लकारेषु सर्वाणि रूपाणि अस्य धातोः कंठतः उक्तानि निगदितानि। एवमेव वृद्धु वृद्धौ वृद्धौ अर्थे वृद्धु धातुः वर्तते। अयमपि प्रचुर प्रयोग विषयः। अस्यापि रूपाणि यथा वृतु धातोः तथैव भवन्ति। लृटि लकारे लृङि लकारे च विकल्पेन परस्मैपदं परस्मैपदे इण निषेधः। लुङि लकारे च विकल्पेन परस्मैपदं परस्मैपदे चलेः अङ्गादेशः। तर्हि अस्य धातोः रूपाणि वक्तव्यानि। लटि वर्धते वर्धेते वर्धन्ते वर्धसे वर्धेते वर्धत्वे वर्धे वर्धावहे वर्धामहे। लिटि बवृधे बवृधाते बवृधिरे बवृधिषे बवृधाते बवृधित्वे बवृधे बवृधिवहे बवृधिमहे। लुटि वर्धिता वर्धितारौ वर्धितारः वर्धितासे वर्धितासाते वर्धितात्वे वर्धिताहे वर्धितास्महे वर्धितास्महे। लिटि विकल्पेन परस्मैपदं भवति। वृद्भ्यः शसनोः इति सूत्रेण परस्मैपदे स्यस्य इण निषेधो भवति। न वृद्भ्यश्चतुर्भ्यः इति सूत्रेण। यथा वृतु धातोः परस्मैपदे वर्त्स्यति इति रूपं तथैव वृतु धातोः अपि परस्मैपदे वर्त्स्यति इत्येव रूपम्। अत्र यः धकारः धातोः अन्त्यः तस्य चर्त्वेन तकारः भवति। वृतु धातौ तकारः उपदेशे एव वर्तते। अत्र उपदेशे धकारः अस्ति, तस्य खरिच इति चर्त्वेन तकारो भवति, रूपं समानं भवति।
परस्मैपदे वर्त्स्यति वर्त्यतः वर्त्स्यन्ति वर्त्स्यसि वर्त्यथ वर्त्यथ वर्त्स्यामि वर्त्स्यावः वर्त्स्यामः। आत्मनेपदे वर्धिष्यते वर्धिष्येते वर्धिष्यन्ते वर्धिष्यसे वर्धिष्येते वर्धिष्यध्वे वर्धिष्ये वर्धिष्यावहे वर्धिष्यामहे। अत्र पाठविरामो विधेयः। ओम शांति शांति शांति।